हरिः वो वेङ्कटेशो वासुदेवः प्रज्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च सेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानादो महीभर्ता मूधरः पुरुषोत्तमः चोलपुत्रप्रियस्यान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णो त्रिकाले यपटे नित्यं पापं तस्य न विद्यते राजद्वारे पटेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानम् ముక్తి ుక్తిక్తిఫలప్రదం విష్ణులైక సోపానం సర్వుఃఖైకనాశనం సర్వైర్యప్రదం నృడా సర్వమంగళకారకం మాయావి పరమానందం త్యక్ स्वामी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामिताद्धप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमोदेवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् हरिः वो वेङ्कटेशो वासुदेवः प्रज्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च सेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः दुष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानादो महीभर्ता मूधरः पुरुषोत्तमः चोलपुत्रप्रियस्यान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णो त्रिकाले पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटेद्घोरे सङ्ग्रामे रिपुसङ्कटे भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशेयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् లోకైక సోపానం సర్వుఃఖైకనాశనం సర్వైశ్వర్యప్రదం నృడా సర్వమంగళకార మాయావి పరమానందం తైకుంఠముత్తమం స్వామీ పుష్కరిణీ తీరే रमया सह मोदते कल्याणाद्भुतगात्राय कामिताद्धप्रदायिनी श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमूदेवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् हरिः वेङ्कटेशो वासुदेवः प्रज्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानादो महीभर्ता मूधरः पुरुषोत्तमः चोलपुत्रप्रियस्यान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णो नमिततेजसः त्रिकाले यः पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटेद्घोरे सङ्ग्रामे रिपुसङ्कटे भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संश्रेयः ऐश्वर्यं राजसम्मानं बुद्धिमुक्तिफलप्रदम् विष्णो सर्वदुःखैकनाशनम् सर्वैश्वर्यप्रदं नृणाम् सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामिताद्धप्रदायिनी श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमोदेवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्धान् साधयाम्यहम् हरिः वो वेङ्कटेशो वासुदेवः प्रज्युम्नोमितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणधोक्षजः श्रीधरः पुण्डरी काक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानादो महीभर्ता मूधरः पुरुषोत्तमः चोलपुत्रप्रियस्यान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णो नमिततेजसः त्रिकाले यः नित्यम् पापं तस्य न विद्यते राजद्वारे पटेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् विष्णो सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणा मायावी मायावीपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी तीरे, रमया सह मोदते कल्याणाद्भुतगात्राय कामिताद्धप्रदायिनी श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमूदेवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशस्तोत्रं सम्पूनम्